माता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदम् विश्वतः परमान्नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायण परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चिज्जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् पद्मकोश प्रतीकाशगुं हृदयं चाप्यधोमुखम् अधोनिश्चावितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्तुलम्बत्या कोशसन्निभम् तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रभुग्निभजन् तिष्ठन्नाहारमजरः कविः तिर्यगूर्ध्वमधः शायी रश्मयस्तस्य सन्तता सन्तापयति स्वन्देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्ध्वाव्यवस्थितः नीलतो यदमध्यस्थाद्विद्युल्लेखेव भास्वर नीवारशूकवत्तन्वी पीताभास्वत्यनूपमा तस्य शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव स हरिः सेन्द्रसोऽक्षरः परमस्वराट् राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे स मे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वगुं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तदाप आपो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवः सुवरोम् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो देहो देवालयो प्रोक्तो जीवो देवः सनातनः देह मेरा देवालयम् देह मेरा देवालयम् जीवुडे सनातन दैवम् नेने ब्रह्मा నిలబడితే ఏ అర్హత నాకుండాలి ఏ అధికారం కావాలి అహం బ్రహ్మాస్మి అహం బ్రహ్మాస్మి దేహ మేరా దేవాలయం జీవుడే సనాతన దైవం ఆత్మాత్వం గిరిజామతి పరిజనాః ప్రాణాః శరీరం గృహం అనలేదా ఆదిశంకరుడు అంతకు మించిన వారా మీరు ఆడంబరము
ఆస్తికులంటే మీరేనా? అస్థికలంటే శరీరమా? శిలా గోపురం ఆలయమా? షఠగోపురమే అర్చనమా? దేహమేరా దేవాలయం, జీవుడే సనాతన దైవం. మయ్యర్పిత మనోబుద్ధిర్యోః మద్భక్తః సమే ప్రియః, మద్భక్తః సమే ప్రియః, మద్భక్తః సమే ప్రియః. విశాలాక్షి, కుండి గణపతి, సాక్షి గణపతి, సిద్ధి వినాయక, విష్ణుమూర్తి,